अतः श्री षोडशबाहुनृसिंहस्तोत्रम्। ॐ भूखण्डं वारणाण्डं परवरविरटं डम्पडं पोरुडम्पं डिं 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 डिडिम्बं दहमपि वहमैः झम्प्रैश्छझम्प्रैः तुल्यास्तुल्यास्तु तुल्याः धुमधुमधुमकैः कुङ्कुमाङ्कैः कुमाङ्कैः एतत्ते पूर्णयुक्तम् अहरः करः पातु मां नारसिंहः। भूभृद्भुजङ्गं प्रलयरववरं प्रज्वलज्वालमालं खर्जन्तं खर्जदुर्जं किकचकचकच्छित्खर्जदुर्जर्जयन्तं भूभागं भोगभागं गगगगहनं गर्दमद्युग्रगण्डं स्वच्छं पुच्छं स्वकच्छं स्वजनजननुतः पातु मां नारसिंहः। येनाभ्रं गर्जमानं लघु लघुमकरो फालचन्द्रार्कदंष्ट्रो हेमां भोजं सरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानं खकट खकटवो भोजजानुः सुरेन्द्रो निष्कृत्योऽहं सराजा गह गह गहतः पातु मां नारसिंहः। शङ्खं चक्रं च चापं परशुमसमिषुं शूलपाशाङ्कुशास्त्रं बिभ्रन्तं वज्रखेटं हलमुसलगदा कन्तमद्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं हलदनलनिभं हारकेयूरभूषं वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः। पादद्वन्द्वं धरित्रीकटिविपुलतरो मेरुमद्यूड्वमूरुं नाभिं ब्रह्माण्डसिन्धुः हृदयमपि भवो भूतविद्वत्समेतः दुश्चक्राङ्कं स्वबाहुं कुलिसनघमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्निः सुविद्युत्सुरगणविजयः पातु मां नारसिंहः। नासाग्रं पीनगण्डं परबलदमनं बद्धकेयूरहारं रौद्रं दंष्ट्राकराळम् अमितगुणगणं कोटिसूर्याग्निनेत्रं गाम्भीर्यं पिङ्गलाक्षं वृकिटितविमुखं केशकेशार्धभागं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः। केके नृसिंहाष्टके नरवरसदृशं देवभीत्वं गृहीत्वा देवन्द्यो विप्रदन्दं प्रतिवचनपयायां यया प्रत्यनैषिः सा पञ्चखड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्ये दैत्यनादं प्रकचविविदुषा पातु मां नारसिंहः। झं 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 झकारं झष झष झषितं जानुदेशं झकारं हुं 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 हुकारं हरितकहसायं दिशे वम्बकारं वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षं लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः। भूतप्रेतपिशाचयक्षगणसः देशान्तरोच्चाटना चोरव्याधिमहाज्वरं भयहरं शत्रुक्षयं निश्चयं सन्ध्याकाले जपतमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरो वरस्तु जयितां सत्पूजितां भूतये। इति श्री षोडशबाहुनृसिंहाष्टकं सम्पूर्णम्।